ओम प्रज्ञां शुक्रपाणिः स्थिरचरविकरं व्याप्यलोकान् वा भोगान् स्थविष्ठान् पुनरपिधिषणोद्भासितान् कामजन्यान् ईत्वा सर्वान् विशेषान् स्वपतिमधुरभं मायया भोजयन्नः मायासङ्ख्यातुरीयं परममृतमजं ब्रह्म यत्तन्नतोऽस्मि सर्वात्मा सर्वद्रव्योऽसौ सर्वाध्यासनिरासकृत् सततं सन्निधत्तां मे हृदये परमशिवः सूत्रभाष्यप्रणेतारौ वेदान्ताद्यप्रभाकरौ वन्दे परस्परात्मानौ बादरायणशङ्करौ। अद्य यः किञ्चित् उपस्थापितं स एव श्लोकः पुनः विस्तरेण कथयिष्यामः। यथा स्वप्ने द्वयाभासं स्पन्दते मायया मनः तथा जाग्रद्वयाभासं स्पन्दते मायया मनः। अत्र मनः इति एकं पदमस्ति, द्वयाभासमिति पदम् अस्ति। तस्य विवरणम् अपेक्षते। यतोहि पूर्वत्र भाष्यकारः सम्बन्धं कथयति, कथं पुनः सतः मायैव जन्म। सतः इत्यर्थद्वयं, विद्यमानस्य अन्यथावभास एव जन्म। मायया नाम मिथ्यावभासः, मिथ्या तृतीया प्रकारार्थः मायारूपेण जन्म। वस्तुतो वस्तु तथैव विद्यते। यथा आकाशस्य नैल्यरूपेण जन्म इत्युच्येत, नैल्यरूपम् आगतं नैल्यरूपेण अवभासते इत्यर्थः। एवं चैतन्यस्य जगद्रूपेण जन्म इत्युक्ते जगद्रूपेण अवभासः। विद्यमानस्यैव इत्युक्तम्। अवधारणं कुतः इत्युक्ते अविद्यमानस्य कथमपि जन्म न सम्भवति। वन्ध्यापुत्रो न तत्त्वेन मायया वापि जायते इति तत्र युक्तिरेव नास्ति। अत्र किञ्चिदेव युक्तिरस्ति, मध्यमाधिकारिणः। पूर्वत्र किमुक्तं, कुत्रचिदपि जन्म न भवति इत्युक्तम्। इदानीं किञ्चित् अध्यारोप्य जन्म भवेत् चेत् विद्यमानस्यैव जन्म इत्युक्तम्। अन्योप्यर्थः सतः इति सद्रूपादात्मन एवम् अवभासते। सर्वत्र सद्व्याप्तमस्ति। नामरूपेषु सर्वत्र सत् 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 इत्येव बुद्धिर्भवति। द्वे बुद्धिः उपलभ्येते सामानाधिकरण्येन इत्युक्तम्। अतः सद्रूपस्यैव अन्यथावभासः जगति इत्युक्तं। तत्रैव विवरणमिदानीं युक्त्या दर्शयन्ति। कथं, यथा स्वप्ने द्वयाभासं स्पन्दते मायया मनः। अत्र उभयत्रापि गौडपादानां स्वप्नस्य जाग्रतश्च समाना प्रतिपत्तिः, निष्पक्षपाता दृष्टिः। तां अवस्थां तया अवस्थया पश्यन्ति। अवस्थात्रयपरीक्षा द्विविधा। जाग्रदृष्ट्या इतरासाम् अवस्थानां परीक्षणम् एकः क्रमः, जाग्रदृष्ट्या परीक्षणम् इति एकं। तया अवस्थया तत्तदवस्थादृष्ट्या परीक्षणं द्वितीयं। तत्तदवस्थापरीक्षा दृष्ट्या गौडपादाः या मया किञ्चित् लिखितं किल, तासा तत्तदवस्थानुभवदृष्ट्या तस्याम् अवस्थायां यो अनुभवो भवति तया दृष्ट्या अवस्थापरीक्षणं क्रियते। अवस्था अनुभवितुः अवस्थां यः अनुभवति तस्यापि परीक्षणं विवेकः क्रियते। इदानीम् अस्मिन् श्लोके स्वप्ने यथा रज्ज्वां विकल्पितः सर्पः रज्जुरूपेण अवेक्ष्यमाणः। अत्र विकल्पितः इत्यस्ति। विकल्पितः इति पदेन अस्माकम् अनुभवो नास्ति, अस्ति इति बुद्धिर्भवति। तदानीं सा विकल्पना। अनुभव अभावे अस्ति इति बुद्धिः कल्पना। लिखामि वा? लिखामि। यतोहि अस्माकं परीक्षायाम् अयं न्यायः, कल्पना नाम का इति। अनुभवाभावे
अस्ति बुद्धिः बुद्धिर्नाम ज्ञानमित्यर्थः अस्ति बुद्धिः कल्पना कल्पना विकल्पना एकैव अर्थः विविधं कल्पयति यत्र अनुभवो नास्ति अस्ति इति बुद्धिः इदानीं दृष्टान्तः अस्य अर्थस्य विवरणाय दृष्टान्तो दातुं शक्यः कुत्र कुत्र अनुभवो नास्ति अस्ति इति बुद्धिर्भवति इत्युक्ते पदार्थः अस्ति गुणाधारत्वेन लोकेपि तथैव किल गुणाः सन्ति गुणाधारत्वेन पदार्थः अस्ति किन्तु गुणः अनुभवे ज्ञायन्ते इत्युच्यते प्रथमं तावत् अध्यारोप गुणास्तु इन्द्रियग्राह्याः गुणाः नाम के शब्दस्पर्शरूपरसगन्धाः एते पञ्चगुणाः इन्द्रियग्राह्याः पञ्चगुणयुक्तं वस्तु तदस्ति इति बुद्धिर्भवति किल तत्र प्रमाणम् अनुभवः किमपि नास्ति एवं पदार्थो विद्यते इति अस्माकं व्यवहारे भवति अत्र श्वेतगुणः भवति स्पर्शगुणेन काठिन्यं लभ्यते स्पर्शगुणः अस्ति श्वेतगुणः अस्ति सुधाखण्डो वर्तते इति बुद्धिरस्ति गुणयुक्तः पदार्थः अनुभवेन गम्यते वा इति पृष्टे आम् अनुभवेनैव इति वदन्ति जनाः किन्तु तत्र अनुभवो नास्ति अनुभवाभावे सुधाखण्डः पदार्थः वर्तते इति चेत् सा कल्पना एकैकशः यत्र यत्र अनुभवो नास्ति तत्र अस्ति इति बुद्धिर्भवेत् तर्हि सा कल्पना एवम् अत्रापि जगति एकैकशः परीक्ष्यमाणे कालः देशः वस्तु अनन्तरं जनाः सर्वमपि परीक्ष्यते कुत्र अनुभवः कुत्र अनुभवाभावः इति तदानीम् अस्माकं स्पष्टं ज्ञायते सत्यम् अत्र अनुभवो नास्ति अनुभवः अन्यः अस्ति इति बुद्धिः अन्यत्र वस्तुतः अस्माकं किं भवति अनुभवस्तु स्वरूपेण साक्षी एव यः उक्तम् अनुभवः त्रिधा इन्द्रियानुभवः अन्तःकरणानुभवः अनन्तरं साक्ष्यानुभवः इति अनुभवः त्रिधा इन्द्रियानुभवः कथं भवति ज्ञानेन्द्रियद्वारा तत्र किम् अनुभूयते पञ्चगुणाः तावदेव तत्रापि गुणाः अपि परीक्ष्यमाणे प्रत्यया एव वर्णरञ्जिताः प्रत्ययाः अन्तःकरणात् ज्ञानकिरणाः बहिरागच्छन्ति चक्षुषः आगतं चेत् रूपप्रत्ययः श्रोत्रेण आगच्छति शब्दप्रत्ययः वर्णरञ्जिताः नाम नानावर्णोपेताः यथा प्रकाशः एवमेव तैस्तैः छिद्रैः अत्रैकं छिद्रम् अत्रैकं छिद्रं तत्तच्छिद्रेण आगतं ज्ञानं साक्षिस्वरूपज्ञानं मनोद्वारा आगतं केवलं मनसा न मनोद्वारा इन्द्रियद्वारा आगतं चेत् तत्र नानाविधाः प्रत्ययाः भवन्ति मनस्सु एकमेव एकं मनः इन्द्रियद्वारा स्वस्थं चैतन्यं प्रवाहयति तदानीम् अत्र किं उच्यते पञ्चगुणाः एते किं भवति सर्वेपि प्रत्ययाः बहिर्रूपमिति नास्ति पूर्वं तावत् रूपमस्ति इति अध्यारोप्य पदार्थो नास्ति इत्युक्तम् इदानीं किमुच्यते रूपमिति नास्ति रूपप्रत्ययमात्रमस्ति इति वदामः रूपप्रत्ययः कुत्र अस्ति मनस्येव मन एव तथा आभाति अतएव महाभारते एकः श्लोकः अस्ति शृण्वती भवति श्रोत्रं स्पृशति स्पर्शमुच्यते जिघ्रति भवति घ्राणम् एवं बुद्धिरेव तत्तदिन्द्रियद्वारा तत्तदिन्द्रियनाम्ना उच्यते बुद्धिव्यतिरेकेण इन्द्रियाणि न सन्ति बुद्धीन्द्रियाणि केवलं द्वारमात्रं गवाक्षद्वारा दृष्टं चेत् गवाक्षे ज्ञानं भवति वा ततः किरणाः आगच्छन्ति गवाक्षद्वारा प्रकाशः आगच्छति अतः गवाक्षस्य प्रकाशदानसामर्थ्यम् इति चिन्तयति चेत् स मूढः गगेन्द्रियेणापि स्पर्शज्ञानम् आगच्छति तत्र गुणानां कदाचित् अत्र तत्र इति भवता उच्यते किल अनन्तरं विवृणोमि अत्र तत्र इति कुत्र प्रत्ययः मनसः प्रत्ययः अत्र अस्ति केचन गुणाः ततः अत्र आगच्छन्ति केचन गुणाः तत्र भवन्ति इति भवता अहं तु वदामि चक्षुषा द्वारा बहिरागतं मनः यद्रूपाकारं भजते मन एव पश्यति भवान् मनसः प्रत्ययं तत्र रूपं पश्यति इति न किं पश्यति मनः पश्यति मनः
दर्शनक्रियायाः कर्म तदानीं किं ज्ञायते अहं यत् पश्यामि तत्र रूपं पश्यामि इति वदामि किल रूपः कश्चन पदार्थः इति पूर्वं कल्पितः पदार्थः नास्ति रूपमस्ति इति किञ्चित् अध्यारोपेण उक्तम् इदानीं रूपमपि नास्ति रूपप्रत्ययः अस्ति इति किञ्चित् ततोपि सूक्ष्मतया दृष्टं रूपप्रत्ययः केन दृश्यते स्वयम् आत्मना इन्द्रियेण न शक्यते अतः मनः तदाकारं भजते एतत्तु सूक्ष्मतमो विषयः मन एव तेन इन्द्रियद्वारा तच्चैतन्येन सह एकम् आकारं भजते यथा स्वप्ने बौद्धस्तथैव वदति बुद्धस्य बहिः कश्चन पदार्थो नास्ति केवलं विज्ञानमात्रं विज्ञानं नाम अन्तःकरणप्रत्ययाः तत्र क्षणे क्षणे भिन्ना भिन्ना भवन्ति एकदा अनुभवदृष्ट्या तस्य वचनं साधु मनःप्रत्ययो नास्ति बहिः पदार्थः अस्ति इति दर्श्यतां शक्यते वा मनः नास्ति पदार्थो अस्ति संस्कृते एको नियमः अस्ति मानाधीनां मेयसिद्धिः मानं नाम किं मानं नाम प्रमाणमिति अर्थः एकः प्रमाणमित्येको अर्थः मानं नाम अनुभवः इत्यर्थः अनुभवाधीना मेय मेय नाम पदार्थस्य सिद्धिः पदार्थाः वर्तन्ते चेत् अनुभवो वर्तेत अनुभवेन विना पदार्थसिद्धिर्न भवति तत्र सिद्धिशब्दः अस्माकं मनसि किमस्ति इत्युक्ते पदार्थाः पूर्वं विद्यन्ते अनन्तरं प्रमाणेन गम्यन्ते तथा नास्ति यथा प्रमाणेन गम्यते तथा पदार्थः अस्ति यदा तु प्रमाणेन न गम्यते न ज्ञायते तर्हि पदार्थस्य अस्तित्वमेव नास्ति अस्मिन् विषये चर्चा अस्ति इदानीं निमील्य इदानीं पदार्थः अस्ति वा न वा इति पृच्छति चेत् यदि रूपमेव पदार्थः यदा निमील्य चिन्तयति रूपं न दृश्यते किल यस्मिन् काले निमीलयति तदानीं रूपमपि नास्ति इत्यर्थः निमील्यापि रूपं वर्तते अनन्तरं विद्यमानं रूपं पश्यामि इति तु सामान्यजनानाम् अनुवादः बौद्धः न अङ्गीकरोति अनुभवानुसारेपि तथा नास्ति अनुभवेन दृष्टम् अस्ति अनुभवेन न दृश्यते नास्ति यस्मिन् काले यस्य अनुभवः तस्मिन् काले एव तस्य अस्तित्वं यस्मिन् काले तस्य अनुभवो नास्ति तस्मिन् काले तस्य अस्तित्वमेव नास्ति इति अयं सिद्धान्तः एते केचन वदन्ति अयं दृष्टिसृष्टिवादः इति दृष्टिसृष्टिवादः न तत्र मानाधीया मेयसिद्धिरित्यत्र मेयस्य अस्तित्वसिद्धिर्वा मेयस्य ज्ञानं वा इत्यस्मिन् विषये विवादः अस्ति मेयस्य अस्तित्वसिद्धिः इति वयं वदामः ते तार्किकाः तथा न वदन्ति ते किं वदन्ति मेयस्य मेयो नाम पदार्थः पदार्थस्य ज्ञानं तु मानाधीनं न तु पदार्थ अस्तित्वमेव मानाधीनम् इति नाङ्गीकुर्वन्ति यदि पदार्थं विद्यते प्रमाणेन दृष्टं चेत् विद्यते इति अङ्गीकरिष्यति वा तर्हि प्रमाणेन अदृष्टं चेत् नास्ति इत्यङ्गीकरिष्यति वा तर्हि यदा अस्ति इति वक्तुं शक्यते अदृष्टं चेत् नास्ति इति कुतः न शक्यते प्रमाणेन दृष्टक यदा यस्मिन् काले प्रमाणदर्शनं भवति कल आप बता रहे थे कि अगर होगा तब एविडेंस दिखा सकते अगर नहीं होगा तो उसका एविडेंस न प्रमाणेन न होगा कथं भवति प्रथमं भवता अभ्युपगम्यते होगा इति तर्हि प्रमाणेन दृष्ट्वा अस्ति इति कुतः नियमः प्रमाणेन विना अस्तित्वम् अभ्युपगम्यते किमर्थं प्रमाणापेक्षा उभयथापि अस्माभिः अङ्गीकर्तव्यं यस्मिन् काले प्रमाणेन दृश्यते तस्मिन् काले अस्ति यस्मिन् काले प्रमाणेन न दृश्यते तस्मिन् काले तन्नास्ति व्यवहारे न शक्यते व्यवहारे किं भवति इदानीं मत्तूरनुभवो इदानीं न भवति इदानीं मत्तूरग्रामो नास्ति इति मया वक्तव्यं भवति किन्तु
यस्मिन् काले मनसा चिन्त्यते यथा यथा तस्मिन् काले तदस्ति इति भवति किल स्मरणेनापि। अतः प्रमाणं नाम किमिति तस्मिन् विषये प्रमाणेन सिद्धे कथं भवति तस्मिन् विषये तत्र किमागतं कल्पितमिति आगतं। कल्पितं नाम अनुभवो नास्ति अस्ति इति बुद्धिः यत्र भवति तत् कल्पितम्। एतत् अग्रे परीक्षां कुर्मः। द्वयाभासमिति पदमस्ति। द्वयं कथं भवति द्वौ अवयवौ यस्य तत् द्वयं लिखन्ति वा त्रयं त्रयः अवयवाः यस्य तत् त्रयम् एवमेव द्वौ अवयवौ यस्य तत् द्वयम्। अहमेव अत्र लिखामि। द्वौ अवयवौ द्वयं मन्त्रः विशिष्टद्वैतमध्ये अस्ति। द्वयमिति मन्त्रः अर्थः न ज्ञातः। द्वयमिति मन्त्रः नाम एकः मन्त्रः अस्ति तस्य द्वयम् इति वदति। द्वौ अवयवौ विद्येते। अत्र बहुव्रीहिसमासः अस्ति। अवयवशब्दः पुल्लिङ्गः। द्वौ अवयवौ यस्य तत् इत्येव वक्तव्यं यस्य सः इति नास्ति। द्वयं त्रयम् इत्येव व्यवहारः। यस्य तत् तत्र समूहस्य समूहशब्दः पुल्लिङ्गः। समूहः इति न अन्यद् एकं पदमस्ति समूहार्थकं जातं कदम्बं निकुम्बम् अमरे विस्तारेण अस्ति। साधु तदेव संख्यायावयवे तयपो अयज्वा इति सूत्रेण द्वयं त्रयम् इति भवति। चतुष्टयं पञ्चतयं तयपो अन्ततः द्वयं त्रयं यस्य तत् सामान्यं। ये चतुष्टयी अष्टतयी दशतयी दाशतयो मन्त्राः ऋग्वेदस्य 10 अवयवाः दाशतय्यः इति ऋचः सन्ति किल स्त्रीलिङ्गत्वा दाशतय्यः इति। दाशतयी दशानाम् अवयवानां 10 अवयवाः यस्यां सा दाशतयी इति भवितव्यं। सामान्य नपुंसकमत्र द्वयं चतुष्टयं 4 अवयवाः यस्य तथैव सर्वत्रापि अवयवशब्दः उच्यते। चतुष्टयमिति एकवचनमेव बहुवचनं नास्ति तत्र। अतः पुरुषद्वयं गच्छति गच्छतः इति न भवति। द्वौ पुरुषौ गच्छतः ज्ञातं वा। एवं द्वयाभासमित्यत्र द्वयम् आभासः यस्य तत् द्वयाभासं मनः इत्यस्य विशेषणम्। आभासशब्दस्तु पुल्लिङ्गः आभासः इत्येव आभासमिति नास्ति। यथा रज्ज्वां विकल्पितः सर्पः रज्जुरूपेण अवेक्ष्यमाणः सन् एवं मनः। अत्र मनःशब्दः अस्ति किल श्लोके। मनःशब्दस्य भाष्यकारः लिखति परमार्थविज्ञप्त्यात्मरूपेण। परमार्थविज्ञप्तिर्नाम परमार्थो अनुभवः। परमार्थोऽनुभवः कः साक्षी एक एव परमार्थोऽनुभवः। इतरे अनुभवास्तु अनुभवेन सह कल्पनापि विद्यन्ते। केवलोऽनुभवो नास्ति। बहु कष्टं तत्र इन्द्रियाणां स्वयम् अनुभवो नास्ति। विषयाणाम् अनुभवे केवलं गुणानाम् अनुभवो भवति। तत्र गुणापि प्रत्ययरूपाः सन्ति। एवं तत्र अनुभवस्य निश्चयो नास्ति। अत्र तु सुनिश्चितः अनुभवः साक्षी सः परमार्थश्चासु विज्ञप्तिश्च। विज्ञप्तिर्नाम अनुभवात्मकः। परमार्थ विज्ञप्ति आत्मा। विज्ञप्तिः आत्मा नाम स्वरूपम्। परमार्थ विज्ञप्ति आत्मरूपेण मनः। अस्माकम् इदानीं मनः अस्ति किल तन्मनः वस्तुतः किं स्वरूपं साक्षिस्वरूपमेव। इदानीं मनः अस्ति इत्यत्र किं प्रमाणम् इति पृच्छति। भवन्तः किं वदन्ति?
मनः अस्ति इति मनसः अस्तित्वं प्रमाणेन साधनीयं। सर्वेषां मनः वर्तते किल, इदानीं स्वानुभवेन कथयतु। मनः अस्ति, मनसैव मनसः तस्य प्रमाणं नास्ति। चक्षुरस्ति, चक्षुरेव प्रमाणमिति न वक्तव्यम्, अन्यदेकम् आश्रयणीयं। ते किं कुर्वन्ति, यतः इन्द्रियाणि किमस्ति तर्कशास्त्रे मनसो लिङ्गम् अने युगपज्ञानानुत्पत्तिः मनसो लिङ्गम् इत्यस्ति। यदि इन्द्रियाणि उद्धृतान्यपि सर्वाणि ज्ञानानि नोद्भवन्ति। यत्र मनः तत्र ज्ञानं भवति। अतः युगपज्ञानं नोत्पद्यते, अतः मनः अस्ति इति अनुमानेन शक्यते इति वदन्ति। इदम् अनुमानं समीचीनं न। कुतः? अनुमानं कर्तुं प्रथमं मनः अभ्युपगन्तव्यम्। अभ्युपगम्य अनन्तरम् अनुमानं क्रियते। अनुमानं केन साधनेन क्रियते? मनसा। मनः अस्ति इति अङ्गीकृत्य मनः अस्ति इति अनुमानं क्रियते वा? अतः मनसः अस्तित्वं प्रमाणेन न सिद्ध्यति, कष्टम्। यदि साक्षी द्रष्टुम् इच्छति मनः अस्ति इति, मनः न भवति। मनसः अयं स्वभावः, अहं सर्वं पश्यामि, मां न कोऽपि पश्यति। यदि मनः भवन्तः पश्यन्ति, मनः किं करोति? स्वकार्यं स्थापयति। उपविश्य मनसि ध्याने उपविष्टानां बह्व्यः चिन्ताः आगच्छन्ति मनसि। का चिन्ता आगच्छति यदि निरीक्षते, मनः किं करोति? चिन्तां त्यजति। मनसा सह संयुज्यते, अहं भावेन गच्छति। यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावं विवाम्भसि। इन्द्रियाणां हि चलतां यदा इन्द्रियैः सह मनः संयुज्यते, अस्य मनः बहिर्गच्छति नाम वस्तुषु चिन्तां करोति। यदा मन एव पश्यति भवान् स्वानुभवेन, मनः निस्तिष्ठति, सर्वचिन्तां त्यजति। अयम् अस्माकम् अनुभवः। अतः मनः अस्ति इति न शक्यते द्रष्टुम्। अत्र किमुक्तं? मनः परमार्थविज्ञात्यात्मस्वरूपेण अवेक्ष्यमाणं। मनः स्वरूपं तावत् साक्षी अनुभव एव, चैतन्यमेव तथा अवभासते इति यदि कश्चित् विवेकेन निश्चिनोति, अत्र विवेकस्य प्राधान्यं। साधु तथा साक्षी एव मनोरूपेण अवभासते। मनः इति किमपि नास्ति। यतोहि मनसि अहं बुद्धिः स्यात् तर्हि मनः चलति। यदा मनसि अहं बुद्धिं त्यक्त्वा केवलः साक्षिरूपेण वयं तिष्ठामः, रूपेण स्थातुं कष्टं। विवेकेन निद्रायां तु स्वयम् आगच्छति, निद्रा विवेकाय न भवति। इदानीं जाग्रते एव निद्राम् अकुर्वन् मनसि तादात्म्यं त्यक्त्वा केवले साक्षी यदि तिष्ठति, तर्हि तस्य ज्ञानं भवति अवश्यम्। अहं ब्रह्मास्मि, तत्स्थानमेव कष्टम्। यच्छेत् वाङ्मनसि प्राज्ञः तद्यच्छेत् ज्ञानात्मनि महति यच्छेत् तद्यच्छेत् शान्तात्मनि। हताभ्यासेन विवेकेन श्रवणेन सर्वकामत्यागेन सर्ववैराग्येन परमप्रेरणा महता प्रयत्नेन यदि तत्र गच्छति, तदानीं तस्यैष आत्मा यमेवैष वृणुते तेन लभ्यः। यमेव साधकः इमम् आत्मानं परमात्मानं साक्षिणं वृणुते, भवानेव अपेक्षितः। अस्माकं मनसि बहवः कामाः सन्ति, साक्षी तत् पश्यति। अस्मिन् मनसि कति कामाः सन्ति, सर्वान् कामाः अनुभूयन्ताम् अनन्तरं पश्यामि। कामाः अनन्ताः, कामानाम् अन्त्यमस्ति वा? अतः यावत्पर्यन्तं कामः भवति तावत्पर्यन्तं ज्ञानं न भवति। यदा सर्वे प्रमुच्यन्ते कामायेस्य हृदिश्रिताः बुद्धौ स्थिताः अथ मत्यो मृतो भवति। अत्र ब्रह्म समष्टि सम्यक् उक्तम्। अत एव मनः साक्षिस्वरूपेण अवेक्ष्यमाणं सत् ग्राह्यग्राहकरूपेण द्वयाभासं स्पन्दते। ग्राह्यग्राहकरूपेण इत्युक्ते ग्राह्यं विषयः, ग्राहकं
मनः इन्द्रियाणि तदेव इन्द्रियविषयद्वारा स्पन्दते एवम् एकमेव स्वप्ने कुतः इत्युक्ते मायया मायायाः युक्तिर्नास्ति मायायाः कथञ्चित् उपपादनं न भवति अस्माकं बुद्धिः किं करोति सर्वत्रापि अहं युक्तिं दर्शयिष्यामि एतत् दर्शयिष्यामि इति गच्छति न शक्यते माया इति अविद्यमानस्य आख्यानम् अविद्यमानम् आभासते अविद्यमानं कथम् एवम् अवभासते इति बुद्ध्या चिन्त्यते न शक्यते निश्चयेन अतः मायारूपेण एवं ग्राह्यग्राहकरूपेण रज्ज्वाम् इव सर्पः तद्वत् अवभासते एवमेव जागृत्यं तथा तद्वदेव जागृते स्पन्दते मायया मनः स्पन्दत इव इत्युक्तम् अत्रापि पश्यतु मनः इत्युक्ते चैतन्यमेव स्पन्दते इति कालिकायामस्ति स्पन्दत इव न तु स्पन्दते यदा भवन्तः मनसि तादात्म्यं हित्वा त्यक्त्वा केवले साक्षी स्थित्वा पश्यन्ति मनः चैतन्यमेव न किञ्चित् स्पन्दते ग्राह्यं ग्राहकं किमपि नास्ति इति निश्चयज्ञानम् उत्पद्यते तदेव आत्मज्ञानम् इदानीं पुनः कथयति एवं स्वप्नेपि द्वयाभासं वर्तते जाग्रतेपि द्वयाभासं स्वप्नेपि अंतःकरणे कल्पितम् असत् बहिर्दृष्टमपि असत् जाग्रत्यपि अंतःकरणे कल्पितम् असत् बहिर्दृष्टमपि असत् अतः अद्वयं च द्वयाभासं मनस्वप्नेन संशयः अद्वयं च द्वयाभासं तथा जाग्रन्न संशयः इत्युक्तम् अद्वयं नाम साक्षी अद्वयं द्वितीयवर्जितम् रज्जुरूपेण सर्पैव परमार्थतः आत्मरूपेण अद्वयं सत् द्वयाभासं मनः इदानीं मनः इत्यस्य साक्षीत्येव अर्थः अस्मिन् प्रकरणे मनः इति कथयन्ति गौडपादाः साक्षिस्वरूपम् अद्वयमाश्रित्य तदेव मनः इति यद्यपि साक्षिस्वरूपात् अन्यं मनः नास्ति मनोरूपेण वर्तते साक्षिस्वरूपं न दृश्यते साक्षिस्वरूपेण वर्तते मनोरूपं न दृश्यते तथा जलस्य तरङ्गाः सन्ति तरङ्गरूपेण पश्यति जलं न दृश्यते जलं केन आच्छादितं तरङ्गेन यदि जलरूपं पश्यति तरङ्गाः न विद्यन्ते इदानीं तरङ्गाः कुत्र नष्टाः जले जलदर्शनेन जलं तरङ्गः यथा तरङ्गः इति अत्र क्रिया अस्ति तत्र क्रिया नास्ति तादात्म्यत आभासमात्रम् एवं चैतन्यं मनः अतएव उक्तम् आत्मरूपेण द्वयं सद् द्वयाभासं मनः स्वप्ने अस्माकम् अस्ति केवलं चैतन्यमेव ग्राह्यग्राहकरूपेण मनैव दृश्यते इदानीं स्वप्ने एवं केवलं मनः वर्तते इति लौकिकानां दृष्टिरपि अस्ति वासनारूपप्रत्ययः स्वप्ने पदार्थो नास्ति एतत्तु जागरितदृष्ट्या उक्तम् जागरितदृष्ट्या उक्तमपि कुत्रचित् दृश्यते जनानां कथमस्ति स्वप्नविषयकं ज्ञानं स्वप्नो नाम कोऽपि पदार्थो नास्ति मनः कल्पनामात्रं वासनानिर्मितप्रत्ययाः अवभासन्ते अत एव बृहदारण्यके किं कृतं स्वयं ज्योतिब्राह्मणे आत्मा स्वयं ज्योतिः इति वक्तव्यमासीत् स्वप्ने तावत् मनः पदार्थरूपेण अवभासते जागृति किमस्ति अस्माकं बुद्धिः मनः अस्ति इन्द्रियाणि सन्ति प्रकाशः अस्ति पदार्थः अस्ति इति एवम् आदित्यादयः ज्योतिषः इन्द्रियाणि भागादीनि इन्द्रियाणि मनः इति त्रयः त्रीणि ज्ञानसाधनानि सन्ति मनः इन्द्रियाणि बाह्यं प्रकाशः इति इदानीं कथयति आदित्यानि न सन्ति स्वप्ने समीचीनम् इन्द्रियाणि सुप्तानि नाम नष्टानि इत्यर्थः इन्द्रियाणां कार्यं तृतीयं यदास्ति मनः स एव प्रपञ्चरूपेण अवभासते एवं प्रपञ्चरूपेण मन एव यदा अवभासते तस्य दर्शनसाधनं किम् आत्मा एक एव अत्रैवायं पुरुषः स्वयं ज्योतिर्भवति इति अस्ति स्वप्ने स्वयं ज्योतिर्भवति इत्यर्थः स्वप्ने आत्मा स्वयं ज्योतिरिति स्पष्टं ज्ञायते इदानीमपि आत्मैव स्वयं ज्योतिः अत्रैवायं पुरुषः स्वयं ज्योतिर्भवति इति बृहदारण्यकवाक्यं तस्य वाक्यस्य अर्थः कः
स्वप्नानुभवपरिशीलनेन आत्मैव ज्योतिः आत्मैव ज्ञानस्वरूपम् अन्यत्र कुत्रापि नास्ति ज्ञानम् इति स्पष्टं ज्ञायते इत्यर्थः। स्वप्ने शरीरे ज्योतिर्भवति, जाग्रते तथा नास्ति, वाक्यस्य तथा नास्ति। एवम् अत्रापि द्वयाभासं यदस्ति, ग्राह्यग्रहणं स्वप्ने यथा तथा न हि स्वप्ने हस्त्यादि ग्राह्यं तद्ग्राहकं वा चक्षुरादि। स्वप्ने हस्त्यादि ग्राह्यं नाम विषयः, तद्ग्राहकं चक्षुरादि इन्द्रियाणि वा द्वयं विज्ञानव्यतिरेकेण नास्ति। अत्र विज्ञानव्यतिरेकेण नाम साक्ष्यव्यतिरेकेण। जाग्रदपि तथैव, अत्रापि पदार्थाः इन्द्रियाणि मनः इति वयं विभागं कुर्मः। विभागकाले अस्माकं त्रीणि, दर्शन अनुभवकाले मन एव पश्यामः। यदा मन एव पश्यामः, मनसः पूर्वं किमस्ति? साक्षी। साक्षी मनः पश्यति इत्यर्थे आत्मरूपेण पश्यति इत्यर्थः। अतः केवलः साक्षी अद्वितीयसाक्षी एव वर्तते। प्रपञ्चाकारेण यदवभासते मनः एव। मनोदृश्यमिदं द्वैतं अग्रे उच्यते, मनोदृश्यमिदं द्वैतं यत्किञ्चित् सचराचरम्। एवं जाग्रदपि तथैव परमार्थसद्विज्ञानमात्र अविशेषात् उभयत्रापि परमार्थतः साक्षिचैतन्यमेव एकमेव वर्तते, ततोऽन्यत् किमपि नास्ति इत्येवं निश्चयः। एतेन किमुक्तं भवति? इदं सर्वं यदयम् आत्मा इत्यस्य वाक्यार्थः स्पष्टं भवति। इदं सर्वमिति बाधसामानाधिकरण्ये लोकदृष्ट्या इदं सर्वम् इत्युक्ते चक्षुषा इन्द्रियगृहीतं मनसा गृहीतं सर्वः पदार्थः सर्वोऽपि चैतन्यमेव साक्षी एव इत्यर्थः। एवम् अग्रिमश्लोकः अयमेव अस्य विवरणार्थं कारिकाकारः स्वयं सङ्ग्रहेण उक्त्वा पुनः विस्तरेण कथयति। समासव्यासपद्धतिः इत्यस्ति। विज्ञानकाले किञ्चित् कथयति, तदेव विस्तरेण कथयति। इदानीं पश्यतु, रज्जुसर्पवत् विकल्पनारूपं द्वैतरूपेण मन एव इति उक्तम्। विकल्पनारूपं नाम अनुभवो नास्ति, केवलं कल्पयति। तादृशं कल्पनं कुत्र अस्ति? मनस्येव। यद्यपि कल्पनापि न सन्ति इति अन्ततः, इदानीं कल्पना कुत्र सन्ति? मनसि। कल्पना नाम किं? पूर्वतमया उक्तम्, अनुभवो नास्ति, अस्ति इति बुद्धिर्वर्तते। ग्राह्यं नास्ति, ग्राहकं नास्ति, प्रत्ययो नास्ति, तथापि अस्ति इति बुद्धिरस्ति। तर्हि एते प्रत्ययाः अन्तःकरणस्थाः ते तथा अस्ति इत्यत्र किं प्रमाणम् इति पृच्छति। प्रत्ययाः सन्ति इत्यत्र किं प्रमाणम्? अन्वयव्यतिरेकलक्षणम् अनुमानमानम्। एतेनैव अस्माकं ज्ञायते यत्र यत्र चैतन्यं तत्र तत्र प्रत्ययः। यत्र चैतन्यं न भवति, केवलं चैतन्यं कदाचित् भवेत्, प्रत्ययो न भवति। एवं कुर्मः, यत्र यत्र प्रत्ययः तत्र तत्र चैतन्यं। प्रत्ययो नाम अन्तःकरणस्य आकारः। प्रत्ययशब्दार्थः कोऽर्थः? अन्तःकरणस्य कश्चन आकारः। सर्वदा अन्तःकरणं किमपि आकारं भजते एव। अन्तःकरणं वर्तते वृत्तिशब्देन सेवार्थः। वृत्तिः प्रत्ययः समानार्थकः। वृत्तिं विना प्रत्ययो न भवति। वृत्तिरेव प्रत्ययशब्देन उच्यते। अन्तःकरणं प्रत्ययं विना न तिष्ठति, वृत्तिं विना न तिष्ठति। आधिक्यैः वदन्ति अखण्डाकारवृत्तिः। वृत्तिश्चेत् खण्डाकारः एव। अखण्डाकारः इति वृत्तिः कथञ्चित् उत्पद्यते। मनसः अखण्डाकारं कर्तुम्, अखण्डस्य आकारं कर्तुं शक्यते वा? नैव शक्यते। वदन्ति आधुनिकाः किं कदाचित् क्लेशम् अनुभवामः, खण्डाकारवृत्तिः उद्भूयते। कुत्रापि अखण्डाकारवृत्ति शब्दोऽपि नास्ति, साक्षात्कारशब्दोऽपि नास्ति। साक्षात्कारशब्दः कदाचित् उपासनासु प्रविष्टः। ब्रह्मात्मैकत्वविज्ञानं अखण्डाकारवृत्तिः इति नास्ति। इदानीं
बुद्धिवृत्तौ तावत् इत्थमहमस्मि इति निश्चयः अस्ति अनुपदिश्यापि मम अहं जातः अहं पुमान् अहं कश्चन गृहस्थः इत्यादि उपदेशमप्राप्य इत्थमहमस्मि इति बुद्धौ निश्चयः अस्ति अन्योपि अस्ति अहं दृश्योऽस्मि इत्युक्ते अन्ये मां पश्यन्ति ते यथा मां दृष्ट्वा सन्तुष्येयुः तथा मम आकारः भवेत् अन्यदृष्ट्यर्थं वेषः तत् स्त्रीणां भवेत् अस्माकं तथा वयं तु सर्वदा द्रष्टारः वयं कदापि दृश्यामः द्रष्टुः दृश्यं द्रष्टुं द्रष्टारं पश्यति वा कुत्रापि न कुत्रापि पश्यति यदि अस्माकं बुद्धिः निश्चितमस्ति अहं सर्वदा द्रष्टा न कदापि दृश्यः इति किमर्थं वेषादिकं किं प्रयोजनं व्यवहारार्थं किमपि करोतु स विषयः भिन्नः किन्तु अहं दृश्यः इति अस्माकं बुद्धौ कदापि न तिष्ठति अहं दृश्योऽस्मि ते मां पश्यन्ति ते एवं मां पश्यन्ति ते माम् अन्यथा जानन्ति ते न जानन्त्येव मां ते यदि मां जानीयुः तेषां स्वरूपं जानीयुः तथा किल मां ज्ञातुम् इच्छन्ति वा भवन्तः भवतां स्वरूपं यदस्ति तज्जानन्ति तर्हि मामपि जानन्ति स्वरूपेण विशेषः यदि दृश्यमानं जानन्ति अन्यथा जानन्ति मामपि अन्यथा जानन्ति भवन्तमपि अन्यथा जानन्ति उभयत्र आरोपज्ञानं व्यवहारे एवमेव स्वात्मानमपि आरोपयति अज्ञानमपि आरोपयति स्वयं नष्टः परां नाशयति स्वयं नष्टः अन्यानपि नाशयति योः भवतः मनसि एवं वर्तते तस्य एवम् अभवत् तस्य किमपि न अभवत् स्वयं सर्वदा चैतन्येन वर्तते यो भवतः एवम् अभवत् तस्य एवम् अभवत् सर्वम् अन्यस्मिन् ते दुष्टाः किल ते स्वयं स्वात्मनि आरोपितवन्तः अन्यानपि आरोपयन्ति एवमस्ति वस्तुतः सर्वेपि सर्वदा सत्यं शिवं सुन्दरं जीवनं किल सुन्दरः एव कुत्रापि एवं नास्ति दोषः ईश्वरस्य दोषस्य सम्बन्धः किन्तु लोके व्यवहारे एवं कल्पयन्ति एतत् किमुक्तम् अस्माकं बुद्धिवृत्तामेव अज्ञानं वर्तते यत्र अज्ञानं वर्तते तत्र किल ज्ञानं भवेत् ज्ञानं बाधते भावरूपमिति न वृत्तिरूपं भावशब्दस्तु पदार्थः वृत्तिः पदार्थः इति नाङ्गीक्रियते अन्ततः तर्हि ज्ञानमपि नास्ति आत्मैव मिथ्याज्ञानं वा मिथ्याज्ञानं लोके प्रसिद्धमिदं मिथ्याज्ञानस्य केन बाधनं क्रियते मिथ्याज्ञानं कुत्र भवति बुद्धौ एव तर्हि बुद्धौ मिथ्याज्ञानम् आत्मनि ज्ञानं भवति वा अस्तु नाम अस्तु इति कुर्मः इदानीं भवतः अध्यारोपदृष्ट्या वयं किं वदामः बुद्धौ अज्ञानं वर्तते इति अध्यारोप्य बुद्धितो विवेकेन बुद्धौ यदज्ञानमस्ति तत् नाशयामः बुद्धौ अज्ञानं नष्टे अज्ञानं मिथ्या सम्यक् भवति आत्मैव भवति इत्यर्थः अस्तु आत्मज्ञानोत्तरं कस्यापि अज्ञानं नास्ति सा ओम् इति ब्रह्म किं भवति सूर्येपि कदाचित् रात्रिरस्ति कदाचित् दिवास्ति कल्प्यते कल्प्यतां कल्पनायां निरङ्कुशत्वं कथञ्चित् कल्पयितुं शक्यते इदानीं लोकानुभवदृष्ट्या लोके तावत् सर्वं ज्ञानं कुत्र भवति बुद्धौ सर्वम् अज्ञानं कुत्र भवति बुद्धादेव सः मूढः इति निन्दति किल किं निन्दति आत्मानं निन्दति वा बुद्धिं निन्दति वा बुद्धिं किल किञ्चिदेव भवतः वचनं समीचीनम् आत्माश्रयः इत्युक्ते अन्यथा किमपि नास्ति ये किं वदन्ति विवरणाश्रय अज्ञानं पदार्थरूपं वयं पृच्छामः पदार्थः ज्ञानेन कुत्रापि बाध्यते वा
अन्यवचनीयत्वं वक्तव्यं बाध्यते इति अङ्गीकारः अस्माकमिति वक्तव्यं पदार्थ भावरूपपदार्थः इत्युक्त्वा भावरूपो नाम भावरूपः इति न तत्त्वान्यतया अनिर्वचनीयभावरूपचिरात्मकः किमपि किमपि अनुभवेन विना यदि उच्येत किं शक्यते भो लोकानुभवस्य अन्यथा परमार्थानुभवस्य लोकानुभवस्य अनुवादः समीचीनः अध्यारोपदृष्ट्या लोकानुभवो यथा वर्तते लोकानुभवे पदार्थरूपः अज्ञानमिति वदन्ति वा बुद्धिः अज्ञानमिति वदन्ति वा कथं वदन्ति लोके अस्मिन् पदार्थे अज्ञानमस्ति इति वदन्ति वा पदार्थे किं भवति बुद्धादेव अतः यथा लोकानुभवस्तथा वक्तव्यम् अध्यारोपापवादकालेपि लोकानुभवेन अध्यारोपः परमार्थानुभवेन अपवादः तथैव भाष्यकारः यथा कथयति यथा अहं वाक्यं वदामि यथा बुद्ध्यार्थस्य शब्दार्थस्य अविक्रिय एव सन् बुद्धिविवेकविज्ञानेन उपलब्धा आत्मा कल्प्यते एवमेव आत्मानात्मविवेकेन बुद्धिवृत्त्या असत्यरूपया परमार्थतः अविक्रिय एव सन् आत्मा विद्वान् इत्युच्यते विद्वान् इति आत्मा विद्वान् इति न भवति इत्यर्थः असत्यरूपया बुद्धिवृत्त्या स्पष्टं भाष्यं यथाचित् भवद्भिः अस्तु क्या उक्तं मया जीवः अज्ञानस्य आश्रयः अस्तु परमात्मा आश्रयः निष्कर्षसिद्धम् उक्तं द्वौ विभागौ स्तः अनात्मा आत्मा अनात्मा तावत् अविद्याविजृम्भितम् अतः विद्योत्तरं तद्दृश्यते आत्मा एक एव विशिष्टः पारिशेष्यः आत्मैव विद्याश्रयः शक्येन सा कापि युक्तिः किन्तु तया युक्ते किं साध्यते तथा उक्त्वा किं भवता अज्ञानं बाध्यते प्रश्नः तैरुक्तम् अहम् अङ्गीकरिष्यामि अतः एकया दृष्ट्या आत्माश्रयः एकया दृष्ट्या जीवाश्रयः एकया दृष्ट्या बुद्ध्याश्रयः इति किन्तु तथा वक्तुम् अध्यारोपस्य करणे अपवादः किमिति वक्तव्यं केवलम् अध्यारोपेण किमपि प्रयोजनं नास्ति अपवादार्थम् अध्यारोपः तथा इदानीं पठामि अन्वयव्यतिरेकलक्षणम् अनुमानम् इत्युक्तम् एतेन ज्ञायते वेदान्तशास्त्रे तर्को नाम अन्वयव्यतिरेकलक्षणः तर्कः ज्ञायते वा अन्वयव्यतिरेकः यत्र यत्र एवं भवति भाष्यकारेण उक्तं स्पष्टं अवस्थाः सञ्चरन्ति सर्वासु अवस्थासु आत्मा अन्वेति अवस्था परस्परं व्यतिरिच्यन्ते अतः यद्यद् व्यतिरिच्यते तस्य अनृतत्वं यद् अन्वेति तस्य सत्यत्वम् इति स्पष्टम् अवस्थात्रय आत्मनः अन्वयी आत्मा व्यतिरिच्यन्ते अवस्थाः अन्वयव्यतिरेकः तत्र विविच्य ज्ञानाय अन्वयव्यतिरेकतर्कस्तु महा शिशुरपि अन्वयव्यतिरेकेण शब्दार्थं जानाति अस्माकं सर्वत्रापि एकपदार्थज्ञाने अन्वयव्यतिरेकेण एव ज्ञानं भवति अनुभवरूपः किन्तु अनुभवव्यतिरेकतर्कः केवलतर्कः शुष्कतर्कः एकं वदामि वा परिहासार्थम् इदानीं वदामि भवतः किमपि अज्ञानं नास्ति इति एका प्रतिज्ञा तर्केण स्थापयामि पश्यतु कस्य अज्ञानं प्रतियोगिज्ञानेन भवति इति सिद्धान्तः जानन्ति वा भवन्तः प्रतियोगिज्ञानं विना अज्ञानं न भवति अज्ञानं कस्य इति भवता वक्तव्यम् इदानीं मम लाटिन् भाषायाः अज्ञानमस्ति इति अहं वदामि इति चिन्तयामि तत्र तर्कः ज्ञात्वा उक्तवान् वा अज्ञात्वा उक्तवान् वा ज्ञात्वा चेत् न जानामि इति विरुद्धम् अज्ञात्वा चेत् तथा वक्तुमपि न शक्यते यावत् लाटिन् भाषा इति उक्तवान् किल लाटिन् भाषा ज्ञातवान् किल वक्तुं ज्ञात्वा किल उक्तवान् अतः लाटिन् भाषां न जानामि इति वचनम् असाधु अतः ज्ञात्वा सर्वत्रापि ज्ञानस्य अभावः इति न भवति केवलज्ञानस्य ज्ञानमपि ग्रेड् अस्ति भाषा इति अस्ति इति ज्ञानं भाषास्वरूपे तद् सामान्यरूपं ज्ञानमस्ति
नास्ति, विशेषरूपज्ञानं नास्ति इत्यर्थः। लोके लोके तथैव अर्थः। तर्केण कथं साध्यते इत्युक्ते अहं वङ्गभाषां न जानामि इत्युक्ते वङ्गभाषा ज्ञातवान् किल, कथं न जानामि इत्युक्तवान्। यदि वङ्गभाषा विद्यते इत्येव न जानाति तर्हि वङ्गभाषां न जानामि इति वक्तुं न शक्यते। अतः कस्यापि कदापि अज्ञानं नास्ति इति तर्कः, अनुभवविरुद्धशुष्कतर्कः। एतादृशाः तर्काः बहवो भवन्ति। अतः बुद्धिव्यामोहो भवति अस्माकम्। अनुभवानुगत्वेन तर्कः आश्रीयते, न तु केवलस्तर्कः न। तदर्थं किल A is equal to B, B is equal to C, therefore A is equal to C इति वदन्ति। केवलस्तर्कः, A किमपि नास्ति, B किमपि नास्ति, मूढस्तर्कः, किमपि प्रयोजनं नास्ति। केवलेन तर्केण बुद्धेः किञ्चित् एवं तर्कं कृतवान् इति भवेत्, प्रयोजनं किमपि नास्ति। अनुभवानुगुणस्तर्केण निश्चितं ज्ञानम् उत्पद्यते। इदानीं पश्यामः, तन्मेवतिरेकलक्षणम् अनुमानमाह। कथं मनोदृश्यमिदं द्वैतं यत्किञ्चित् सचराचरं मनसो ह्यमिनीभावे द्वैतं नैवोपलभ्यते। अत्र मनश्शब्देन पूर्वत्र उक्तं साक्षी तथा, अथवा एकया लोकविवाहदृष्ट्या मनः इत्यपि शक्यते। साक्षी एव मनोरूपेण अवभासते इत्युक्तं। यदा चञ्चलमिति वयं वदामः, चैतन्यस्य चाञ्चल्यं मनः, केवलं मनः इति नास्ति, तत्र अहमिति बुद्धिः स्यात्। अहं अन्तःकरणे तादात्म्यताङ्गतः चिन्तयामि इति वदति। इदानीं मनोदृश्यम् इत्युक्ते मनसा दृश्यं वा, मनसि दृश्यं वा, मन एव दृश्यं वा, त्रिधा विग्रहः। मनसा दृश्यं, मनोदृश्यं, मनसि दृश्यं, मनसा दृश्यम् एको अर्थः, मनसि दृश्यं, त्रयमपि भवति। मन एव दृश्यम्, अन्यत् दृश्यं किमपि नास्ति। यद् दृश्यमस्ति तन् मन एव। भाष्यकारः किं वदति, तेन हि मनसा विकल्प्यमानेन दृश्यं मनोदृश्यं विकल्पयति इत्यनेनैव अनुभवो नास्ति इत्यर्थः। विकल्प्यमानेन मनसा, ओ एवमस्ति एवमस्ति एवमस्ति, कल्पयति कल्पयति कल्पयति, केवलं पदार्थान् कल्पयति इति न, ततोप्यधिकं कल्पयति। कथम्, एकं पुष्पमस्ति इति चिन्त्यताम्, ओ तत् पुष्पमस्ति इति प्रथमं गन्धेन रूपेण कल्पयति, कल्पयित्वा सुन्दरं समीचीनम् इति पुनः कल्पयति। कुतः समीचीनं, कारणरूपेण दृश्यताम्। यदि कारणरूपेण पश्यति, किमस्ति तद् मृद्वा, तत् सर्वपुष्पवत् एको वर्णः, कश्चन वर्णः कश्चन गन्धः, सुन्दरं सुन्दरं समीचीनं शोभनमिति यदा कल्पयति, ततः परं किं भवति, अपेक्षितं मम इति कामः भवति। कामस्य कारणं कल्पना, अतः भयस्य कारणमपि कल्पना। अतएव अंतःकरणे रागस्य वा द्वेषस्य वा कामस्य वा भयस्य वा बन्धनाय वा सर्वत्रापि कल्पना एव मूलम्। प्रेम्णोपि कल्पनायुक्तं प्रेम्णे अभिमानः, तत्रापि कल्पना मूलम्। भ्रान्तिप्रत्ययनिमित्त इत्युक्तं किल, कल्पनानिमित्तप्रेम भवति, विवेकनिमित्तप्रेम भवति। प्रेम तु द्विविधः, द्विविधं प्रेम। अत्र पश्यतु, एकः अस्माकं ग्रामे वानराणां ग्रहणं कर्तव्यं। वानराणां नाम जानन्ति किल, ते सर्वत्र ते किं कुर्वन्ति, भूमौ एकं ताम्रघटम् एवं कुर्वन्ति, गर्ते स्थापयित्वा तत्र सर्वत्र गच्छन्ति। एतावदेव द्वारम्, अन्ततः चणकान् निक्षिपन्ति। चणकाः जानन्ति किल, चणकास्तु वानराणाम् इष्टं। ते किं कुर्वन्ति, वानरः आगत्य अन्तः हस्तं क्षिपन्ति। यदि चणका गृहीता चेत् मुष्टिः किञ्चित् उत्तमः भवति किल, आकर्षुं न शक्यते। मुष्टिः अन्तः गच्छति, चणकगृहीताश्चेत् बहिर्नागच्छति चेत् बुद्धिमत्ता न, चणकं मुक्त्वा अहं गच्छामि इति न, अस्माकं मनः तादृशं। वयं वानराः तत्र गत्वा तस्मिन् विषये पठिताः, तत् त्यक्तं चेत् मुक्ता भवेम। तद् गृहीत्वा अयो मम बन्धनं बन्धनं
केन बन्धनं कल्पनामात्रेण बन्धनं मम पुत्रः वाक्यं न शृणोति पत्नी न शृणोति भवतः कल्पना भवान् त्यज सर्वं कल्पनां त्यज पत्नी अपि नास्ति पुत्रोऽपि नास्ति बन्धनं किमपि नास्ति कल्पनामात्रेण बन्धनं कृत्वा अभिमानं कृत्वा एतत् कुतः त्यज चलकान् गच्छ कामबन्धनमेवेदं नान्यदस्ति एवम् अस्माकमपि विषयान् चिन्तयतः तद्ग्रहणम् अन्या एका कथा अस्ति चत्वारः शिष्याः एकः गुरुः वृष्टिकालानन्तरं शीतकालो भवति वृष्टिकालस्य अस्माकं ग्रामे प्रायेण कार्तिकमासपर्यन्तं वृष्टिकालः ततः परं नवम्बर् मासे शैत्यं नदीं पश्यति एकं कम्बलं प्रवहति शीतकाले धर्तुं शक्यते इति शिष्यम् उक्तवान् आम् आनयामि इति सः तरणेन गतवान् कम्बलं गृहीतवान् किञ्चित् आकृष्टवान् तीरमागतं नागतम् निम्नप्रदेशे गच्छन् अस्ति गुरुः आक्रोशति मुक्त्वा गच्छ मुक्त्वा चेत् अहं मुञ्चामि एषः भल्लूकः मां न मुञ्चति सः कम्बलं न भल्लूकः निमग्नः भल्लूकः उपरि केवलं रूपं दृश्यते किल तद्भल्लूकेन गृहीतः अहं मुक्तवान् भल्लूक एवं पुरुषः गत्वा तद् गृह्णन्ते इदानीम् अहं मुञ्चामि सा न मुञ्चति सा कायति बहु समीचीना कथा तदेव विवेकेन यदि विवेकः वर्तते कुत्र दोषः इति अस्माकं बुद्धौ दोषः अस्माकं बुद्धौ कल्पनाः सन्ति कल्पनया स्वयं गृहीत्वा अयो मम कष्टमस्ति कथं को वा मुञ्चयति अनन्तरं किं करोति अन्यत्र गत्वा भवन्तः कथञ्चित् माम् उपरि आशीर्वादं कृत्वा अनुग्रहं कृत्वा मुञ्चति कस्यापि अन्येन किमपि कर्तुं न शक्यते स्वयं स्वकल्पनायाः स्वभयस्य च स्वबन्धस्य च अपगमो विवेकेनैव कर्तव्यम् अस्तु अत्र एवं मनोदृश्यमिदं द्वैतं मन एव दृश्यं मनसि दृश्यं मनसा दृश्यं सर्वं मनः इति प्रतिज्ञा सर्वं नाम इदं सर्वम् इत्यर्थः दृश्यमानं सर्वं मनः दृश्यमानं सर्वं मनः इति प्रतिज्ञा कुतः इत्युक्ते यथा स्वप्ने किं भवति सर्वं दृश्यं मन एव जाग्रत्यपि सर्वं दृश्यं मन एव कल्पनाः एव तद्भावे भावात् तदभावे अभावात् तद्भावे नाम मनस्यः मनो वर्तते द्वैतप्रपञ्चं मनः न वर्तते द्वैतप्रपञ्चकल्पना नास्ति मनः पश्यति स्वप्नः मनः नास्ति स्वप्नो नास्ति सुषुप्तिः एवं तद्भावे मनसः भावे दृश्यस्य भावात् मनसः अभावे दृश्याभावात् अयमेव अन्यते लक्षणं यत्र यत्र मनो वर्तते तत्र तत्र दृश्यं द्वैतं यदा मनः न भवति तदा द्वैतं नास्ति अतः मन एव दृश्यम् इति निर्णयः इदानीं सुवर्णस्य च अङ्गुलीयकस्य च अन्वयः यत्र यत्र सुवर्णः तत्रैव अङ्गुलीयकम् अथवा यत्र यत्र अङ्गुलीयकं तत्र तत्र सुवर्णः सुवर्णाभावे अङ्गुलीयकः भावः अतः अङ्गुलीयकं सुवर्णमेव एवं दृश्यं सर्वं मन एव इति निर्णयः एष तु अन्वयव्यतिरेकलक्षणस्तर्कः तद्भावे भावात् तदभावे अभावात् मनसो हि अमनीभावे निरुद्धे अत्र पदं निरुद्धे इति अस्ति निरुद्धे इति पदेन यत्नः विवेकेन दर्शनेन इत्यर्थः निरुद्धे इति पदस्य विवेकदर्शनेन बाधिते अस्माकं काञ्चीनगरं गतं तत्र एकस्यां पेटिकायां परमाचार्याणां मूर्तिरस्ति किं तत् एतावत् बृहत् प्रकोष्ठम् किमपि अस्ति अन्तः स्थितः काञ्चीनगरे अत्रैव उपविष्टः नैव मृताः को उक्तवान् इति भ्रान्तिः भवति दृष्ट्वा वृक्षणं क्षणमात्रम् अनन्तरं गमनितम् ओ ते सिद्धिं गताः इदानीं नास्ति तादृशी मूर्तिः अस्माकं प्रथमक्षणे तथा भवति एवमेव अत्रापि विवेकदर्शनम् इति क्रियते तदानीं मनसः मुक्तिः भवति अन्यथा
मनसः प्रयत्नेन किं वदति वृत्तिनिरोधः क्रियते अन्यप्रयोजनं स्यात् तेन किञ्चित् प्रयोजनं विवेकेन दर्शनीयं विद्यमानेपि मनसि इदं केवलं चैतन्यमेव चैतन्येन अतिरिक्तं किमपि नास्ति इति प्रथमतो विवेकः अग्रे मनोनिग्रहोऽपि उच्यते विवेकेन यस्य दर्शनम् उत्तमाधिकारेण अतएव निरुद्धे इत्युक्ते विवेकेन बाधिते अग्रे अस्य पश्यतु विवेकदर्शनाभ्यास वैराग्याभ्यां द्विवचनमस्ति विवेकदर्शनाभ्यासश्च वैराग्यञ्च विवेकेन दर्शनस्य अभ्यासः अभ्यासः नाम केवलम् आवृत्तिरीत्या कथञ्चित् विवेकेन मनः कथमस्ति इति आगत्य तत् मनः तिष्ठ भवान् कीदृशः किं करिष्यति पश्यामि इति विवेकेन दृष्ट्वा भवान् चैतन्यमेव अन्तःकरणं चैतन्यादतिरिक्तं नास्ति इति यावत्पर्यन्तम् अनुभवावसाननिश्चयो भवति तावत्पर्यन्तं विवेकदर्शनाभ्यासः करणीयः अत्र अभ्यासः आवृत्तियुक्तः तादृशाभ्यासः विवेकदर्शनाभ्यासे परमं साधनं वैराग्यं यतोहि वैराग्यं विना मनः न तिष्ठति गच्छति तदा वैराग्येन विवेकदर्शनाभ्यासेन एतदेव गीतासूक्तम् अभ्यासेन तु कौन्तेय अत्र अभ्यासशब्देन पूर्वत्र किञ्चित् योजितं विवेकदर्शनाभ्यासेन वैराग्येन च तदेव भाष्यकारेण उक्तं विवेकदर्शनाभ्यास वैराग्याभ्यां निरुद्धे पूर्वत्र निरुद्धे नाम बाधिते रज्ज्वामिव सर्पे दृष्टान्तः सर्पः यथा रज्ज्वां बाधितः लयङ्गते वा सुषुप्ते तत्तु स्वयं भवति इदानीं विवेकस्य यदा मनः स्वयं लीनं भवति तदानीमपि द्वैतं न दृश्यते द्वैतं नैव उपलभ्यते सुषुप्तेपि द्वैतं नैव उपलभ्यते विवेकदर्शनेन बाधितेपि न लभ्यते तयोः भेदः अस्ति विवेकदर्शनेन बाधितं चेत् इदानीमेव ज्ञायते आत्मैव इति सुषुप्ते किञ्चित् ज्ञानं भवति केवलं स्वाभाविकः भगवान् सर्वेषां जीवानाम् एकमनुग्रहं कृतवान् प्रत्यहं तेन सह समानः दर्शनं नाम परमात्मनो दर्शनम् एवं दर्शनं न तादात्म्यतया दर्शनम् एकमालिङ्गनं करोति भगवान् सुषुप्तौ पञ्चः मास्तु शरीरं मास्तु मनः किमपि मास्तु तादृशं प्रेम सर्वेषां जीवानां भगवतः सर्वदा विद्यते स दुष्टो वा स्यात् रोगी वा स्यात् शत्रुः वा स्यात् नीचो वा स्यात् नीचोऽपि पापमणितोऽपि विनिन्दितोऽपि ब्रूयात् तवाहमिति यस्तु किलैकवारं तं यच्छसि जनिलोकमिति व्रतन्ते आप्रातः आरभ्य रात्रिपर्यन्तं प्रतीक्षते मामिच्छति वा एषः जीवः मामिच्छति वा मम आत्मैव एषः अहमन्यः न भवतो अनन्यः इति भगवान् साक्षित्वेन प्रतिक्षणं प्रतीक्षते एषः मूढः कः अंतःकरणाभिमानी जीवः तत्र तत्र पतति वानरवत् नृत्यति तत्र सुखं कुत्रापि सुखं नास्ति इति अन्ततो वाक्यं ज्ञायते इदं सर्वं नापेक्षितमिति रात्रौ एकादशवादने कदाचित् नापेक्षितं किन्तु परमात्मैव अपेक्षितः इदं सर्वं नापेक्षितं तदा कदाचित् भगवतः एवं सत्यं नापेक्षितं चेत् अहमेव अपेक्षितः स्यात् अस्य जीवस्य एकम् आगच्छति अहं भवः अनन्यः तेन क्षणेन षट्घण्टा व्यवहारदृष्ट्या वस्तुतो सुषुप्तो कालः नास्ति षट्घण्टाः कथं नीयन्ते जलमिव स्फुरति सर्वं स्वस्थम् एवम् अत्र सर्वम् जगन्नाथः मनः कल्पयित्वा मालिन्यं करोति परमात्मा सर्वं मालिन्यं प्रत्यहं निवारयति एतदेव कार्यम् कुर्मः कस्य वा विवेकस्य एवं भगवान् हृदये वर्तते सः माम् अत्यन्तमिच्छति भगवतः दृष्ट्या अहमात्मा गुणादेशः अहमात्मा इति वदति उपनिषत्सु ब्रह्म आत्मानं ज्ञातवान् आत्मा ब्रह्म ज्ञातवान् इति नास्ति ब्रह्म आत्मानं जीवस्य यथार्थं स्वरूपं ज्ञातवान् तेन अहं ब्रह्मास्मि इति ज्ञानम् अभवत् ब्रह्मवायुनग्रासि तदात्मानमेव अहं ब्रह्मास्मि इदानीं वयं जीवाः इति लोकदृष्ट्या अहं ब्रह्मास्मि इति
स्वरूपं ज्ञायते संशयः भिन्नः किन्तु श्रुतिः कथयति ब्रह्म आत्मानं ज्ञातवान् चेत् इदानीमपि ये जानन्ति ते ब्रह्मस्वरूपेणैव स्वस्वरूपं जानन्ति। अतः प्रथमं वाक्यं सर्वेषां समानं, द्वितीयं तद्यो देवानां मन्त्रबुद्ध्यता इति लोकबुद्ध्या। देवाः न सन्ति, ऋषिरपि नास्ति, मनुष्योऽपि नास्ति, यो देवानां प्रतिबुध्यता स एव तदभवत्, तथा ऋषीणां तथा मनुष्याणाम् इत्यादि बृहदारण्यके सम्यक् अस्ति। विवेकदर्शनाभ्यास वैराग्याभ्यां रज्ज्वामिव सत्त्वे लये गते वा सुषुप्ते द्वैतं नैवोपलभ्यते इति अभावात् मनसः अभावात् सिद्धं द्वैतस्य असत्त्वं मनः कदापि न भवति। तत्र भावाः युक्ताः सन्ति, आदावन्ते च यन्नास्ति वर्तमाने तथा द्वैतदर्शनं सर्वदा न भवति। अतः द्वैतस्य असत्त्वं विवेकेन द्रष्टुं शक्यम् इत्युक्तम्। अग्रे गच्छामः। कथं पुनः अमनीभावः इति अमनीभावः अस्ति। अमनीभावः नाम आत्मस्वरूपेण दर्शनमित्यर्थः। अमनीभावो इति कश्चन अमनीभावः आगच्छति, एका अवस्था इति वदन्ति, तुर्यावस्था तुर्यातीतावस्था सर्वम् इच्छैव। तुर्यावस्था तुर्यातीतावस्था इति वदन्ति वा, केवलम् आत्मस्वरूपेण निश्चयेन वर्तते, एकमेव पर्याप्तं। तत्र वदन्ति अमनीभावः, कोऽपि अमनीभावः नास्ति। अमनीभावशब्दस्य विवेकेन आत्मदर्शनम् आत्मनिश्चयेन मनः नास्ति, आत्मैव इति ज्ञानम् अमनीभावः उच्यते। इदानीं क्रमशः पुनः उच्यते। आत्मसत्यानुबोधेन न संकल्पयते यदा अमनस्तां तदा याति ग्राह्याभावे तदग्रहम्। पठन्तु नाम पुनः मम कण्ठे। आत्मसत्यानुबोधेन न संकल्पयते यदा अमनस्तां तदा याति ग्राह्याभावे तदग्रहम्। पुनः आत्मसत्यानुबोधेन यदा अमनस्तां तदा याति ग्राह्याभावे तदग्रहम्। अत्र अस्मिन् श्लोके अमनीभावस्य साधनमुच्यते। आत्मसत्यानुबोधेन, आत्मसत्यानुबोधेन नाम आत्मैव सत्यम् इत्यनुबोधः, अनुभवेन बोधः, अनुबोधः अथवा अनु शास्त्राचार्योपदेशमनुबोधः, अनुबोधः उभयथा शक्यते। शास्त्राचार्योपदेशमनु स्वानुभवमनु बोधः भवति, बुद्धौ निश्चयः भवति। किमिति? आत्मैव सत्यं, ततोऽन्यत् किमपि नास्ति। तेन मनः न संकल्पयते, ततः परं संकल्पं न करोति। संकल्पप्रभवान् कामानि इति वदन्ति किल, संकल्पस्य द्वितीयमेव नास्ति, किमर्थं संकल्पयते? यदि द्वितीयं विद्येत तत् संकल्पयति। सर्वम् आत्मैवेति निश्चिते कुतः पुनः संकल्पम्? अस्मिन् श्लोके प्रथमं द्वितीयं पदमस्ति किल, तदेव अत्यन्तं ज्ञातुं कष्टम्। आत्मैव सत्यम्, आत्मपदार्थः कः? साक्षी, स्वरूपमित्यर्थः। आत्मा हि नाम स्वरूपं, साक्षी स एव सत्यं, तदितरत् आत्मनिर्भरमित्यर्थः। तर्हि सत्यशब्दस्य पुनः लोके कथं मन्यन्ते सत्यं नाम, अनन्तरं शास्त्रे सत्यं नाम किं मन्यन्ते, अनुभवेन कोऽर्थः सत्यं नाम इति विचारः करणीयः। सत्यपदार्थविवेकः एतदेव कष्टम्। अन्यत् सर्वं सुलभम्। आत्मैव सत्यमिति किञ्चित् विवृणामि। सत्यं किम् इति प्रश्नः। सत्यस्य लक्षणम् उच्यते। लोकबुद्धिमनुसृत्य वयं वदामः, ततः परमार्थानुभवे किं सत्यमिति ज्ञायते। लोके किं मन्यन्ते सत्यमिति? वाचिकसत्यं मास्तु, वस्तुतः सत्यं, वस्तु सत्यं। वाचिकं सत्यं तद् नीतिगुणः सत्यं वदति, तादृशं सत्यं न। सत्यमिदं
इदम् असत्यम् इति वस्तुदृष्ट्या किम् उच्यते किं सत्यं अनुभवात्मकं पदं सत्यं न लोकबुद्धौ तावत् यद् इन्द्रियेण गृह्यते तत् सत्यमिति वदन्ति किल दृश्यं दृष्टं सत्यमिति वदन्ति किं वदन्ति दृष्टं दृष्टं चेत् दृष्टं सत्यम् इति एकं नियमः दृष्टं सत्यं नाम विवरणम् अपेक्षते मृगमरीचिका दृष्टं तत् सत्यं न सत्यं समीचीनं किन्तु लोके जनाः किं वदन्ति मृगमरीचिका प्रमाणान्तरेण बाध्यते इदं प्रमाणान्तरेण न बाध्यते इति वदन्ति मृगमरीचिका चेत् गत्वा एवं हस्तं क्षिपामि चेत् आर्द्रं न भवति अतः तत्र जलं नास्ति इति अन्येन प्रमाणेन ज्ञायते अत्र इदं दृष्टं कथं बाध्यते इति ते पृच्छन्ति अतः दृष्टं सत्यम् इत्यत्र प्रश्नद्वयमस्ति दृष्टमात्रं यद्यदृश्यते तावन्मात्रं सत्यं वा एकः प्रश्नः दृष्टस्यैव इति कार्यम् दृष्टस्यैव सत्यत्वम् उत वा अदृष्टस्यापि सत्यत्वं वा एकः प्रश्नः द्वितीयः प्रश्नः दृष्टस्य दर्शनकालमात्रसत्यत्वं वा उत अदर्शनकालेपि इति एक प्रथमः प्रश्नः द्वितीयः प्रश्नः दृष्टस्यैव सत्यत्वं किम् इति प्रश्नः एषोऽपि प्रश्नः सत्यं वा प्रश्नद्वयं भवति तृतीयः प्रश्नः अस्ति दृष्टं यथा दृश्यते तथैव सत्यं तेन रूपेण वा अन्यद् रूपेण वा यथा दृश्यते तथैव दृष्टं यथा दृश्यते इति प्रश्नत्रयं भवन्तः उत्तरं कथयन्तु अहम् उत्तरमान्तः मम यथामति कथयामि तत्र प्रश्नं दृष्टस्यैव सत्यत्वं न अदृष्टस्य इत्युच्यमाने दृष्टं वस्तु येन दृश्यते स दृष्टो भवति वा अदृष्टो भवति वा येन दृश्यते अदृष्टं तर्हि अत्र अदृष्टः द्रष्टा इति चिन्त्यताम् द्रष्टा अदृष्टः बैक् अस्ति सः पश्चादस्ति दृश्यस्य पश्चात् द्रष्टा वर्तते द्रष्टा न विद्यते इति अङ्गीक्रियते वा द्रष्टारं विना दृश्यं दृश्यते इति केनापि शक्यते वा अरे द्रष्टा एक ब्राक् अस्ति ब्राक् नाम सर्वेषां दृश्याणां पश्चादेको द्रष्टा वर्तते सः सर्वदा अदृष्टः अदृष्टो नाम दृश्येन वा अन्येन इन्द्रियेण वा नैव दृश्यते
एतेन किं भवति दृष्टस्यैव सत्यत्वमिति उच्यमाने द्रष्टा किं भवति असत्यमिति भवति द्रष्टा असत्यं दृष्टं सत्यमिति युज्यते वा द्रष्टा असत्यं नाम द्रष्टा नास्ति दृश्यमस्ति एवं कर्तुं शक्यते वा अथवा द्रष्टापि दृष्टत्वेन भवेत् तर्हि अस्ति इति अङ्गीकरिष्यति एवं भवति ज्ञातं वा द्रष्टा अस्ति कः द्रष्टा इति विवेकः नापेक्षितः एको द्रष्टा वर्तते तस्य स्वरूपं किमिति अन्यथा चिन्तयिष्यामः प्रथमं तावत् द्रष्टा वर्तते इति प्रतिज्ञा कुतः अन्यथा दृश्यं नैव दृश्यते द्रष्टा नास्ति चेत् दृश्यं दृश्यते वा नैव दृश्यते इदानीं द्रष्टा अस्ति इति अङ्गीकारः द्रष्टा दृष्टत्वादस्ति वा अदृष्टत्वादस्ति वा द्रष्टा केनचित् दृष्टः चेत् अस्ति इति अङ्गीकरिष्यामि चेत् पुनः किं भवति तं द्रष्टारम् अन्यो द्रष्टा तं द्रष्टारम् अन्यो द्रष्टा इति अवस्था भवति अथवा ओ तथा नास्ति द्रष्टा दृष्टः न केनापि अदृष्टशब्दस्य न केनापि दृष्टः इत्यर्थः अदृष्ट लोके तावत् अदृष्टशब्दस्य अन्यथा उपयुज्यते पुण्यपाप इत्यार्थः तस्मिन् अर्थे न केनापि करणेन दृष्टः तथा किल अतः द्रष्टुः सत्यत्वम् अङ्गीक्रियते वा न वा अङ्गीक्रियते चेत् दृष्टस्यैव सत्यत्वम् इति वाक्यं दुष्टम् अतः लोके यत् एतन्मन्यन्ते कथम् एतेन एको अनुभवं अनुभवानुसारी युक्तिः ज्ञातो वा उच्यते व्याख्यास्यति वा दृष्टः इति लोके प्रसिद्धिः अस्ति लोके दृष्टो नाम अहं दृष्टा अस्मि भवान् मां पश्यति वा समीचीनं दृष्टा नाम एवं विभागः करणीयः इदं सर्वं दृश्यं तत्र एकः द्रष्टा वर्तते द्रष्टा नाम कान्शियस्नेस् इति चिन्त्यतां कान्शियस् चैतन्यं तत्र द्रष्टुः स्वरूपं वक्तुं मम मया यतोहि एकया मनः द्रष्टा अन्यया दृष्ट्या साक्षी द्रष्टा अन्यानि इन्द्रियाणि द्रष्टव्यानि मनः दृश्यते वा मनः द्रष्टुं ततः परं चैतन्यं चैतन्यम् इतरत्र दृश्यम् एषा प्रक्रिया एका द्रष्टुदृश्यप्रक्रिया सत्यत्वनिर्णयाय इदानीं दृश्यं दृष्टस्यैव दृश्यत्वमिति नियमः गतः यतः द्रष्टा अस्ति इति अस्माकं वयम् अङ्गीकुर्मः अतः नियमस्य अनुभवेन दृष्टस्य नियमस्य पुनः परिष्कारः कर्तव्यः परिष्कारो नाम नियमेनैव अन्यथा कुर्मः तथा मास्तु दृष्टस्यैव इति नास्ति दृष्टस्य इदं द्वितीयं दृष्टस्य दर्शनकालमात्रसत्यत्वं वा उत अदर्शनकालेपि अस्ति इति अङ्गीकुर्मः यदा दर्शनं भवति तस्मिन् क्षणमात्र अस्ति सत्यमिति अदर्शनं भवति चेत् तदापि अस्ति वा तदापि अस्ति चेत् किं भवति सकृद्दृष्टं सर्वदा अस्ति इति अङ्गीक्रियेत यदा यदा इदानीं सकृत् कुत्रापि दृष्टम् ओ तथैव अस्ति अहं बहु दशकृत्वः वाराणसीं गतवान् एकैकस्मिन्नपि अनुभवः भिन्नः इदानीं दशधा काशी दृष्टा दशसु प्रकारेषु किं सत्यम् एकरूपं नास्ति तदानीं तथा अनुभवः इदानीम् एवम् अनुभवः अन्यदा अनुभवः एवम् अनुभवभिन्नत्वे दृष्टस्य दर्शनकाले प्रथमकाले यथा दृष्टं द्वितीयकाले यथा दृष्टम् उभयोर्विरोधश्च शर्करा अस्ति पिबति मधुरा अस्ति पिबति कथमिति मधुरया रोगः आगतः शर्करां पिबतु अय्यो मृत्युः पूर्वम् अनुभवेन साधुमिति उक्तवान् मधुरमिति इदानीं किं वदति इदानीं शर्करादृष्ट्या
तत् मधुरा वा दुष्टा वा उत्तमं वा इत्युक्ते तस्मिन् काले तथा तथा भवति। अतः यस्मिन् काले यथा यथा दृष्टं तथा तथा सत्यम् इति शक्यते वा? एवम् अङ्गीक्रियते। तर्हि पूर्वकालदृष्टं नृतं तस्य सत्यस्य बोधं भवति इति वक्तुं शक्यते। सत्यस्य बोधः विद्यमानमेव सत्यं दर्शनकालमात्रं। दर्शनकाले दर्शनाभावे कथं विद्यते? सत्यस्य बोधः भवति। सत्यं तु पूर्वमेव विद्यते इति। तर्हि एवं पृच्छामि, पूर्वमेव विद्यते इत्यस्य प्रमाणं किं? दर्शनाभावे किं प्रमाणं स्यात्? मया न दृष्टं, विद्यते। किं विद्यते? इदानीं मया एतत् प्रथमं तत्र आगतं, बेलूरुमठः अस्ति, समीचीनमस्ति, किमपि श्रुतं। मया श्रुतस्य कल्पना भवति, सा भिन्ना। किन्तु दर्शनाभावे अहं विद्यते इति चिन्तयामि, किं स्वरूपं चिन्तयामि? कल्पना चेत् सत्यं कथं भवति वा? सत्यं चिन्तनं सर्वदा असत्यं भवति। तथा अनुभवः एव सत्यमिति। भवता किम् उक्तम्? अनुभवाभावेपि सत्यं विद्यते, पूर्वमेव विद्यते इत्युक्तं। पूर्वमेव विद्यते इत्यस्य किं प्रमाणम्? अनुभवः नास्ति, वस्तु अस्ति। न केनापि कुत्रापि किमपि दृष्टमपि एकं सत्यं वस्तु अस्ति, केवलं वदति कल्पनामात्रम्। अतः प्रमाणं विना वस्तु अस्ति इति अभ्युपगम्यते चेत् किमर्थं प्रमाणापेक्षा? किं प्रत्यक्षेण विना कथं? प्रत्यक्षाश्रितम् अनुमानं, प्रत्यक्षं नास्ति, अनुमानं कथं क्रियते वा? अनुमानं केवलम् अनुमानं चेत् अस्माकं मध्ये सन्देहः सः अनुमानः सन्देहः विद्यते वा? तथा केवलम् अनुमानं चेत् अनुमानमात्रं भवति, किमपि न भवति। अत्र एवं भवति। अतः दर्शनकालमात्र सत्यत्वम् इति नैव अङ्गीकर्तुं शक्यते। अदर्शनकालेपि विद्यते इति केचन वदन्ति। अदर्शनकाले अस्ति इति वक्तुं प्रमाणं नास्ति। दृष्टं यथा दृश्यते तथैव सत्यं वा? येन प्रकारेण दृश्यते तथैव वर्तते वा? अन्येन प्रकारेण वर्तते, अन्येन प्रकारेण दृश्यते इति सन्देहे कः निर्णयः? इदानीं पश्यामि अहं, यथा दृश्यते तथैव वर्तते वा, अथवा अन्यथा विद्यते अन्यथा दृश्यते? यथा आकाशः, यथा नौकाभ्रमणे तटस्थः भ्रमति, किं सन्दिह्यमाने किमस्ति प्रमाणं? निर्णयः सन्दिह्यमाने सति इदानीम् एवम् अस्ति। अत्र अस्ति, अत्र यथा दृश्यते तथा अस्ति इति वयम् अङ्गीकुर्मः। दृश्यमानं यथा विद्यते तथा दृश्यते वा, अन्यथा विद्यते अन्यथा दृश्यते वा? प्रायः सर्वोपि पदार्थाः अन्यथा विद्यते अन्यथा दृश्यते। जलमस्ति, सर्वे पदार्थाः वा मूलकारणरूपेण विद्यन्ते, अन्य आकारेण अवभासन्ते। कार्यकारणदृष्ट्या चिन्त्यताम्। इदानीं घटो विद्यते वा? न, मृद्विद्यते, घटो दृश्यते। एवं सर्वत्रापि कारणरूपेण विद्यते, कार्यरूपेण दृश्यते। अन्यथा विद्यते अन्यथा दृश्यते। अतः किं भवति? दृश्यत्वं दृष्टं वस्तु अस्ति इति न भवति। एतदपि असाधु। दृष्टं सत्यं वा इत्यत्र प्रकारत्रयम् उक्तम्। अन्योपि प्रकारः अस्ति चेत् उच्यताम्। इदानीं दृष्टं सत्यं न, परिष्कारः क्रियते। केवलेन अनुभवेन अर्थक्रियाकारित्वं सत्यम् इति सत्यस्य लक्षणं द्वितीयं। दृष्टं सत्यं न, अर्थक्रिया इदं लोके न मन्यन्ते। अर्था नाम प्रयोजनमित्यर्थः।
अयमर्थः एवं वा ये क्रियायां येन प्रयोजनं भवति येन वस्तुना येन पदार्थेन येन पदार्थेन वस्तुना येन वस्तुना क्रियायां प्रयोजनं भवति तत् सत्यं। यथा जले पीते पिपासावगच्छति स्थापिते एवं भवति। प्रयोजनं क्रियायां भवति चेत् स पदार्थः सत्यः इति अङ्गीकर्तव्यं लोके। साधु वा इति पुनर्विमर्शः। कदाचित् सत्येन अमृतेनापि प्रयोजनं भवति किल। अमृतमिति निश्चितेनापि सर्पः न दृष्टः न दष्टः। दष्ट इति भ्रान्तिः भयं मरणं च भवति। तर्हि अमृतेन मरणम् अभवत् किल। प्रयोजनं नाम परिणामः जातः। प्रयोजनं न केवलं लाभः। प्रयोजनशब्दार्थस्तु कश्चन किमपि अस्माकम् अनुभवः भवति तावदेव न। इदानीम् अस्माकं जीवने प्रायेण अमृतेनैव प्रयोजनं। टीवी अस्ति सर्वम् अमृतं तेन प्रयोजनं किञ्चित् कालमिति न कियन्तं कालं प्रयोजनं टीवी दर्शनेन सर्वं मिथ्यैव। तत्र कार्यानं चलति तत्र टीवी यानि एतावदस्ति कार्यानं चलति वा जनाः एवं वदन्ति तत् प्रातरारभे उपविश्य तत्रैव भोजनं। तत्र गृहजनानां परस्परम् एवं नास्ति। असति पञ्चनिमेषास्ति। एवं द्वितीयमस्ति किल यत्र यत्र प्रयोजनवत्तं तत्र तत्र सत्यत्वम् इति नास्ति। नियमस्य भङ्गः अस्ति। अन्यच्च प्रयोजनं येन भवति तत् कारणेन भवति वा तत् कार्येण भवति वा। इदानीम् अहम् अङ्गुलीयकं धरामि वा सुवर्णं धरामि वा। प्रयोजनं भवति अङ्गुलीयकेन प्रयोजनम् इति उच्यते वा सुवर्णेन वा। यदि कार्येण प्रयोजनं यदि कारणेन सुन्दरम् इति उच्यते। कार्यं सुन्दरं वा कारणं सुन्दरं वा। कारणं सुन्दरं चेत् कारणे प्रेम भवति वा अस्माकं। कार्यं सुन्दरं वा अय्यो दुष्टं भवति मलिनं कार्यं सर्वत्र। सुन्दरं तावत् सुवर्णमेव। सुन्दरस्य सौन्दर्यं कार्ये अभिव्यज्यते इत्युच्यते। कार्यं सुन्दरं न किं सुन्दरं कारणमेव सुन्दरं। कारणस्य सौन्दर्यं कार्ये विभिद्यते। जीवे सौन्दर्यमस्ति। देहः सुन्दरमिति भार्या बिभ्यति तस्मिन् काये जानते वा। यदि देहे सौन्दर्यं स्यात् मृतं देहं को आगच्छति वा अयो अयो। अस्माकं ग्रामे एका पतिव्रता आसीत्। पतिः मृतः। प्रायेण अन्तकाले पश्यन्ति तम् आनेतुं गतः अयो मम भयम् आं न एतावन्तं कालं तेन सह सुप्तम् आलिङ्गितम् इदानीं दर्शनार्थम् अय्ययो मम भयम् यदि अहं पश्यामि अहमपि गृहे सत्यम् उक्तं गतवति वायौ देहापाये भार्या बिभ्यति। भार्याः इति बहुवचनं बिभ्यति इति बहुवचनं वदति। एका भार्या न बह्व्यः भार्याः बिभ्यति। याः मम सौन्दर्यविषये बहु जिज्ञासा अस्ति। सौन्दर्यमीमांसा अवश्यं करणीया। सुन्दरं तु तावत् मूलं स्वरूपं सुन्दरं तद् मूलं स्वरूपं यावदनुगतं कार्येषु तत्र तस्य सौन्दर्यम् अत्र अभिव्यज्यते। एष भ्रान्तः इदं सौन्दर्यम् इदं सुन्दरम्। अतएव वार्ताकाराः हसन्ति शुभ्रो सुनासा सुमुखी सुनेत्रा चारुहासिनी रामेति आलिङ्गते अशिखिम्। अशिखिं नाम विष्ठाविग्रहम् इत्यर्थः। लेट्रिन् मध्ये यदस्ति तस्य विग्रहं शुभ्रो सुनासा सुमुखी सुनेत्रा चारुहासिनी इति भ्रान्त्या कल्पयते। वैराग्यार्थम् उच्यते। अस्तु अद्य एतावत्पर्यन्तम् इतोपि सत्यस्य लक्षणं नोक्तं भाष्यकारेणैव उक्तं। तदेव यद्रूपेण यद् निश्चितं तद्रूपं न भवेत्। अस्माकं सिद्धान्तः लक्षितश्चेत् पूर्वपक्षे अस्माकम् आदरो न भवति। पूर्वपक्षप्रथमम् उपस्थाप्य अन्ततः सिद्धान्तम्